नमः सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हे ममये मुनिगणवन्दितमोक्षप्रदायनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवस्वपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय माम् ్యలక్ష్మ్యై నమకలి కల్షనాశిని కామిని వైదికూపిదమే క్షీరసముద్భవమంగళ రూపి మంత్ర నివాసిని మంత్రను మంగళదాయని అంబుజవాసిని దేవగణాశ్రితపాదయు జయ హే మధుసూదనకామిని ధాన్యలక్ష్మి సదా పాళయమా यलक्ष्म्यै नमः जय वरवर्णिनि वैष्णविभार्गविमन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रकलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापै मोषिनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदा पालय माम् ॐ गजलक्ष्म्यै नमः जय जय दुर्गति नाशिनि कामिनि सर्वफलप्रदशस्त्रमये रद गजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर पादयुते जय जय हे गज लक्ष्मी सदा पालय म ओम संतान नमः ऐक गवाहिने मोहिनी चक्रिणि रागयि वर्धिने गानमये गुणगण विधिलोकैषिप्तस्वर नुत गाननुते पादयुते। जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि सदा पालय माम् ॐ विजयलक्ष्म्यै नमः जय कमलासिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनोदयना मत्चेता कुंकुमद सोराबोषित वासित वाद्यनुते कनकमयस्तते वैभव वन्देत शंकर जयसिक महान्यपते जय जय हे मदशोधन कारमेने विजय लक्ष्मी सदा पालय मां ओम विद्या लक्ष्मी नमः थ सुरी भारति बागविशोकनाशिनमे मणिमय भूषितक विभूषण शांति सवृतहा मुखे नव निधि कलिमहारिणि हस्तयुते जय जय हे मधुशोधन विद्या लक्ष्मी सदा पालय ओम धनलक्ष्म नमः ధిమిిమిి ధిమిిం ధిమిిం ధిమిుందువినా పూర్ణమయే గుమ నాద సువాద్యనుతే నినాదు పురాణ కథాగణ సుపూజిత వైదిక మార్గ ప్రదర్శయు జయ జయ హే మధుసూదనకామిని శ్రీధనలక్ష్మి సదా పాలయమా नमस्तुभ्यं वरदे कामरूपिणे विष्णुवक्षस्थलारूढे भक्तमोक्षप्रदायिने शङ्खचक्रगदायुक्ते ईश्वरूपिणि ते जयहा जगन्मात्रे च मोहिन्यै मङ्गलं शुभमङ्गलं मङ्गलं शुभमङ्गलम्